अधुना अहम कविश्री मयूरभट्टविरचितं सूर्यशतकस्य पाठं करिष्यामि। कविश्री मयूरभट्टविरचितं सूर्यशतकं सूर्योपासनापरं प्राचीनमेकं प्रशस्यतरं काव्यम्। अस्य पदानि समकालिकानां बाणादीनामिव प्रायशः समासबहुलानि। कवेः अनुप्रासप्रीतिः गाढ़तरा परिलक्ष्यते। जम्भारातिभकुम्भोद्भवमिव दधतः सान्द्रसिन्दूररेणुं रक्ताः सिक्ता इव उभय हृदयगिरितटी धातुधाराद्रवस्य आयान्त्यातुल्यकालं कमलवनरुचे वारुणावो विभूत्यै भूयासुरभासयन्तो भुवनमभिनवा भानवो भानवीयाः भक्तिप्रहवाय दातुं मुकुलपुटकुटिक्रोटरक्रोडलीनां लक्ष्मीमाकृष्टुकामा इव कमलवनोद्घाटनं कुर्वते ये कालाकारान्धकारा ननपतितजगत्साध्वसध्वंसकल्याः कल्याणं वह क्रियासुः किसलयरुचयस्ते कराभास्करस्य गर्भे शम्भोरुहाणां शिखरिश्च शिताग्रेषु तुल्यं पतन्तः प्रारम्भे वासरस्य व्युपरतिसमये चैकरूपास्तथैव निष्पर्यायं प्रवृत्तास्त्रिभुवनभवनप्राङ्गणे पान्त्युष्मान् उष्माणं सन्तताध्वस्रमजम्योभृशं बिभ्रतो वृन्धपादाः प्रभ्रस्यत्युत्तरीयत्विषितमसि समुद्वीक्ष्य वीतावृतीन् प्राग् जन्तुस्तन्तुन्यथा यानतनुवितनुते तिग्मरोचिर्मरीचीन् ते सान्द्रीभूय सद्यः क्रमविशददशाशादशाली विशालं शश्वत्सम्पादयन्तोऽम्बरममलमलं मङ्गलं वो दिशन्तु न्यक्कुर्वन्नोषधीशे मुषितरुचिशुचेवौषधीः प्रोषिताभा भास्वद्ग्रावोद्गतेन प्रथम्यो कृताभ्युद्गतिः पावकेन पच्छछेदव्रणाश्रिक्श्रुत इव दृशदो दर्शयन् प्रातरद्रेः आताम्रस्तिभ्रभानोरनभिमतनुदेस्ताद्गभस्त्युद्गमो वः शीर्णघ्राणाङ्घ्रिपाणिनिव्रणिभिरपघनैर्घर्घराव्यक्तघोषान् दीर्घाघ्रातान् घौघै पुनरपि घटयत्येक उल्लाघयनियः घरमांसोस्तस्योऽन्तरद्विगुणघनघृणानिघ्ननिर्विघ्नवृत्तेः दत्तार्घाः सिद्धसङ्घैर्विधततु घृणयः शीघ्रमङ्घो विधातम् विभ्राणामामनत्वं प्रथममथ तवैवांशवः प्रांशवो वः क्रान्ताकाशान्तरालास्तदनु दशदिशः पूरयन्तस्ततोऽपि ध्वान्तादाच्छिद्यदेव द्विषीव वलितो विश्वमाश्वश्नुवानाः कृच्छाणिच्छ्राय हेलोपहसितहरयो हारिदस्वाहरन्तु उद्गाढेनारुणिम्ना विदधति बहुलं ये ऋणस्यारुणत्वं मूर्धोद्धूतौ खरीनक्षतरुधिररुचो ये रथाश्वाननेषु शैलानां शेखरत्वं श्रितशिखरिशिखास्तन्वते ये दिशन्तु प्रेङ्खन्तः खेखरांसोः खचितदनुमुखास्ते मयूखाः सुखं वः दत्तानन्दाः प्रजानां समुचितसमयाकृष्टसृष्टैः पयोभिः पूर्वाह्णे विप्रकिरणा दिशि दिशि विरमत्यग्निसंहारभाजः दीप्तांसोर्दीर्घदुःखप्रभवभवभयोदन्वदुत्तारनाओ गावो वह पावनानां परं परिमितां प्रीतिमुत्पादयन्तु बन्धध्वंसैकहेतुं शिरसि नतिरसाबद्धसन्ध्याञ्जलीनां लोकानां ये प्रबोधं विदधति विपुलां भोजखण्डाशयेव युष्माकं ते स्वचित्तप्रथितपृथुतरप्रार्थनाकल्पवृक्षाः कल्पन्तां निर्विकल्पं दिनकरकिरणाः केतवः कल्मषस्य धारारायोधनायापदि शपदि करालम्बभूताः प्रपाते तत्त्वालोकैकदीपास्त्रदशपतिपुरप्रस्थितौ विथ्य एव
निर्वाणोद्योगियोगिप्रगमनिचितनुद्वारिवेत्रायमाणाः त्रायन्तां तीव्रभानुर्दिवसमुखसुखारस्मयः कल्मषाद्वः प्राचीप्रागाचरन्त्यो नतिचिरमचले चारुचूडामणित्वं मुञ्चन्त्यो रोचनाम्भः प्रचुरमुदिशामुच्चकैश्चर्चनाय चाटूत्कैश्चक्रनाम्नां चतुर्मविचलैर्लोचनैरर्च्यमानां चेष्टन्तां चिन्तितानामुचितमचनमाश्चण्डरोचीरुचो वः एकं ज्योतिर्दृशौदे त्रिजगति गतितान्यब्जजास्यैश्चतुर्भिः भूतानां पञ्चमं यान्यलमृतुस्तथा खट्सु नानाविधानि युष्माकं तानि सप्तत्रदशमुनिनुतान्यष्टदिग्भाञ्जिभानुर्यान्ति प्राह्ण्वेनवत्वं दश दधतु शिवं दीधितानां शतानि आवृत्तिभ्रान्तविश्वाः श्रममिव दधतः शोषिणः शोष्मणेव ग्रीष्मे दावाग्नितप्ता इव रसमसकृद्ये धरित्र्याद्धयन्ति ते प्राविश्यात्तपानातिशयरुज इवोद्वान्ततो याहि मर्तौ मार्तण्डस्या प्रचण्डाश्चिरमशुभभिदेभीषवो वो भवन्तु तन्वानादिग्बधूनां समधिकमधुरालोकरम्यामवस्थाम् आरूढप्रौढिले सोत्कलितकपिलिमालङ्कृतिः केवलैव उज्जृम्भाम्भोजनेत्रद्युतिनिदिनमुखे किञ्चिदुद्भिद्यमाना श्मश्रुश्रेणीव भासां दिशतु दश्यति शर्मघर्मत्युषो वः मौलिन्दोर्मयि समोषिद्युतिमिति वृषभाङ्केन यः शङ्किनेव प्रत्यग्रोद्घाटिताम्भोरुहकुहरगुहासु स्थितेनेव धात्रा कृष्णेन ध्वान्तकृष्णस्वतनुपरि भवत्रश्नुनेव स्तुतोलं त्राणायस्तात्तनीयानपि तिमिररिपोः स त्विषामुद्गमो वः विस्तीर्णं व्योमदीर्घा सपदि दशदिशो व्यस्तवेलाम्भशोऽब्धीन् कुर्वद्भिर्दृश्यनानानगरनगाभोगपृथ्वीं च पृथ्वीं पद्मिन्निच्छाप्स्यते यैरुषसि जगदपि ध्वंसयित्वा तमिस्रा मुस्रा विस्रंसयन्तो द्रुतमनभिमतं ते सहस्रत्युषो वः अस्तव्यस्तत्वशून्यो निजरुचिर्निशानश्वरः कर्तुमीशो विश्वं वेश्मेव दीपः प्रतिहततिमिरं यः प्रदेशस्थितोऽपि दिक्कालापेक्ष्यासौ त्रिभुवनमटतस्तिग्मभानोर्नवाख्यां यातः शातकृतव्यां दिशि दिशतु शिवं सोर्चिषामुद्गमो वः मागान्म्लानिं मृणाली मृदुरिति दैवा प्रविष्टो हि लोकं लोकालोकस्य पार्श्वं प्रतपति न परं यस्तदाख्यार्थमेव ऊर्ध्वं ब्रह्माण्डखण्डस्फुटनभयपरित्यक्तदैर्घ्यो दिशिम्नि स्वेच्छावस्यावकाशावधिरवतु सवस्तापनो रोचिरोघः अश्यामः काल एको न भवति भुवनान्तोऽपि वीतेऽन्धकारे सद्यः प्रालेयपादो न विलयमचलश्चन्द्रमा अप्युपैति बन्धः सिद्धाञ्जलीनां न हि कुमुदवनस्यापि यत्रोज्जिहाने तत्प्रातः प्रेक्षणीयं दिशतु दिनपतेर्धाम कामाधिकं वः यत्कान्तिं पङ्कजानां न हरति कुरुते प्रत्युताधिक्यरम्यां नो धत्ते तारकाभां तिरयति नितरामाशु यन्नित्यमेव कर्तुं नालं निमेषं दिवसमपि परं यत्तदेकं त्रिलोक्याः चक्षुः सामान्यचक्षुरविसदृशमगभिद्भास्वतस्तान्महो वः क्ष्मां क्षेपीयः छपाम्भः शिशिरतरजलस्पर्शतर्षादृतेव द्रागासानेतुमाशाद्विरदकरशरः पुष्कराणीव बोधं प्रातः प्रोल्यङ्घ्य विष्णोः पदमपि घृणेवातिवेगाद्दवीय सिद्धामद्योतमाना दहतु दिनपतेर्दुर्निमित्यं द्युतिर्वः नो कल्पापाय वायोरदयरेदलक्ष्माधरस्यापि गम्या गाढोद्गीर्णो ज्वलश्रीरहनिनरहिता नो तमः कज्जलेन प्राप्तोत्पत्तिः पतङ्गान् पुनरुपगतामोषमुष्णत्तिशो वो वर्तिः शैवान्यरूपा सुखयतु निखिलद्वीपदीपस्य दीप्तिः निःशेषा सावपूरप्रवणगुरुगुणश्लाघनीयस्वरूपा पर्याप्तं नोदयादौ दिनगमसमयोपप्लवेऽप्युन्नतैव अत्यन्तं यानभिज्ञा क्षणमपि तमसा साकमेकत्र वस्तुं बृन्धस्येद्धारुचिर्वो रुचिरिव रुचितस्याप्तये वस्तुनोऽस्तु
बिभ्राणः शक्तिमाशु प्रशमितबलवत्तारकौर्जित्य गुरुविं कुर्वाणो लीलयाधः शिखिनमपि लसच्चन्द्रकान्तावभासम् आदध्यादन्धकारे रतिमतिशयिनीमावहन्वीक्षणानां बालो लक्ष्मीमपारामपरि इव गुहो हरपतेरातपोवः ज्योत्स्नां शाकर्षपाण्डुद्युतितिमिरमशीशेषकल्मासमीषद् द्रिम्भोद्भूतेन पिङ्गं सरसिजरजसा सन्ध्याशोणशोचिः प्रातः प्रारम्भकाले सकलमपि जगच्चित्रमुन्मीलयन्ति कान्तिस्तीक्ष्णतिसोक्ष्णां मुदमुपनयतात्तूलिकेवातुलां वः आयान्ति किं सुमेरोः सरणिररुणितापाद्मरागैः परागैः आहोषित्सस्यमाः रजनविरचिता वैजयन्तीरथस्य माञ्जिष्ठीपृष्ठवाः बलिविधुतशिरश्चामरालीनुलोकैराशङ्क्यालोकितैवं सवितुरघनुदेस्तात्प्रभातप्रभावः ध्वान्तध्वंसं विधत्ते न तपतिरुचिमन्नातिरूपं यनक्ति न्यक्त्वं नीत्वापि नक्तं न वितरति तरां तावदहनस्त्विषम्यः स प्रातर्माविरंसि दशकलपटिमा पूरयन्युष्मदाशा मासाकाशावकाशावतरणतरुणप्रक्रमोरकप्रकाशः तीव्रं निर्वाणहेतुर्यदपि च विपुलं यत्प्रकर्षेण चाणु प्रत्यक्षं यत्परोक्षं यदिह यदपरं नश्वरं शाश्वतं च यत्सर्वस्य प्रसिद्धं जगति कतिपये योगिनो यद्विदन्ति ज्योतिस्तद्विप्रकारं सवितुरवतु बाह्यमाभ्यन्तरं च रत्नानां मण्डनाय प्रभूति नियतोद्देशलब्धावकाशं वह्नेर्दावादिदग्धुं निजजडिमतया कर्तुमानन्दमिन्दोः यच्च त्रैलोक्यभूषा विधिरगदहनं ह्लादिवृष्ट्यासु तद्धो बाहुल्योत्पाद्यकार्याधिकतरमवतादेकमेवार्कतेजः मीलच्चक्षुर्विजिह्मः श्रुतिजडरसनं निघ्नितघ्राणवृत्ति स्वव्यापाराक्षमत्वक्परिमुषितमनः श्वासमात्रावशेषं विस्रस्ताङ्गं पतित्वा स्वपदपहरतादश्रियम् ऊर्कजन्मा कालव्यालावलीढं जगदगद इवोत्थापयन् प्राक्प्रतापः निःशेषं नैशमम्भः प्रसभमपनुदन्नश्रुलेशानुकारी स्तोकस्तोकापनीतारुणरुचिरचिरादस्तदोषानुषङ्गः दाता दृष्टिं प्रसन्नां त्रिभुवननयनस्यासु युष्मद्विरुद्धं बध्याद्बन्धस्य सिद्धाञ्जनविधिरपरः प्राक्तनोर्चिः प्रचारः भूत्वा जम्भस्य भेत्तुः ककुभिपरिभवारम्भभूः शुभ्रभानोर्बिभ्राणा बभ्रुभावं प्रसभमभिनवां भोजजृम्भा प्रगल्भा भूषा भूयिष्ठशोभा त्रिभुवनभवनस्यास्य वैभाकरी प्राग् बिभ्रान्ता भ्राजमाना विभोतविभोद्भूतये सा विभावः संसक्तं सिक्तमूला दभिनवभुवनोद्यानकौतूहलिन्या यामिन्या कन्यैवा मृतकरकलशावर्जितेनामृतेन अर्कालोकः क्रियाद्दो मुदमुदय शिरश्चक्रवालालवाला दुद्यनबालप्रवालप्रतिमरुचिरः पादपप्राक्प्ररोहः भिन्नं भासारुणस्य क्वचिदभिनवया विद्रुमाणां तिषेव त्वङ्गन्नक्षत्ररत्नद्युतिनिकरकरालान्तरालं क्वचिच्च नान्तरनिःशेषकृष्णश्रियमुदधिमिव ध्वान्तराशिं पिबस्ताद् दौर्वः पुरोऽप्यपुरोऽग्निरिव भवदघप्लुष्टैर्कावभाषः गन्धर्वैर्गद्यपद्य व्यतिकरितवचो हृद्यमातोद्यवाद्यै राद्यैर्यो नारदाद्यैर्मुनिभिरभिनुतो वेदवेद्यैर्विभिद्य आसाद्यापद्यतेयं पुनरपि च जगद्यौवनं सद्य उद्यन् उद्योतोद्योति तद्यौरुद्यतु दिवसकृतोषाववद्यानि ओद्य आवानैश्चन्द्रकान्तैश्च्युततिमिरतया तानवात्तारकाणाम् एणाङ्कालोकलोपादुपहतमः सामोषधीनां लयेन आरादुत्प्रेक्ष्यमाणा क्षणमुदयतटान्तर्हितस्या हिमांशोः आभाप्राभातिकीवोऽवतु न तु नितरां तावदाविर्भवन्ति सा नौ दये नारुणितदलपुनर्यौवनानां वनानां
आलीमालीढपूर्वा परिहृतकुहरोपान्तनिम्नातनिम्ना भावो भावोपशान्तिं दिशतु दिनपतेर्भासमाना समाना राजीराजीवरेणो समसमयमुदेतीव यस्या वयस्या उज्जृम्भाम्भोरुहाणां प्रभवति पयसां या श्रियेणोष्णतायै पूष्णात्यालोकमात्रं न तु दिशति दृशां दृश्यमाना विधातं पूर्वाद्रेरेव पूर्वं दिवमनु च पुनः पावनी दिग्मुखानाम् एनां शयिनी विभासौ नुदतु नुतिपदैकास्पदं प्राक्तनीवः वाचां वाचस्पतेरप्यचलभिदुचिताचार्यकाणां प्रपञ्चैर्वैरञ्चानां तथोच्चारितचतुरऋचां चाननानां चतुर्णाम् उच्चेतार्चासु वाच्यच्युतिशुचिचरितं यस्य नोच्चैर्विविच्य प्राच्यं वर्चश्चकासच्चिरमुपि चुनुतात्तस्य चण्डार्चिषो वः मूर्ध्यन्ध्रेर्धातुरागस्तरुष्किश्लयो विद्रुमौघः समुद्रे दिग्माङ्तङ्गोतमाङ्गे स्वभिनवनिहितः सान्द्रसिन्दूररेणुः शिम्नी व्योम्नश्च हेम्नः सुरशिखरिभुवो जायते यः प्रकाशः शोणिम्नासौ खरांसो रुषसि दिशतु वः शर्मशोभैकदेशः अस्ताद्रीशोत्तमाङ्गे श्रितशशिनितमः कालकूटे निपीते याति व्यक्तिं पुरस्तादरुणकिशलये प्रत्युषः पारिजाते उद्यन्त्या रक्तपीताम्बरविशदतरो दीक्षिता तीक्ष्णभानोर्लक्ष्मीर्लक्ष्मीरिवास्तु स्फुटकमलपुटापाश्रयाश्रियसेवः नोदन्वाञ्जन्मभूमिर्न तदुदरभुवो बान्धवाः कौस्तुभाद्या यस्याः पद्मं न पाणौ न च नरकरिपुरस्थले वासवेश्म तेजोरूपा परैव त्रिषु भुवनतलेष्वादधाना व्यवस्थां सा श्रीश्रेयांसि दृश्याद शिशिरमहशो मण्डलाग्रोद्गतावः रक्षन्तुच्छूर्णहेमोपलपटलमलं लाघवादुत्पतन्तः पातङ्गाः पङ्गोऽज्ञाजितपवनजवावाजिनस्ते जगन्ति येषां वीतान्यचिह्नोन्नयमपि वहतां मार्गमाख्यातिमेरा उद्यन्नुद्दां द्युप्तिर्द्युमणिमणिशिलावेदिका जातवेदाः प्लुष्टाः पृष्ठेषुपातैरतिनिकटतया दत्तदाहातिरेकैरेकाः क्रान्तकृत्स्नत्रिदिवपथपृशश्वासशोषाश्रमेण तीव्रोदन्यास्त्वरन्ता महितविहतये सप्तयः सप्तशप्ते रभ्याशाकाशगङ्गाजलसरलगलावाङ्नताग्राननावः मत्वान्यान् पार्श्वतोष्वान् स्फटिकतटदृशदृष्टदेहाद्रवन्ति व्यस्ते हन्यस्तसन्धेयमिति मृदुपदा पद्मरागोपलेषु सादृश्यादृश्यमूर्तिर्मरकतकटके क्लिष्टसूता सुमेरोर्मूर्धन्या वृद्धिलब्धध्रुवगतिरवतु ब्रन्धवाः बलिर्वः हेलालोलं वहन्ती विषधरदम्नस्याग्रजेनावकृष्टा स्वरवाहिन्याः सुदूरं जनितजवजया स्यन्दनशयशदेन निर्व्याजं तायमाने हरितिमनिनिजे स्फीतफेनाहितश्रीः अश्रेयांशश्वपङ्क्तिः शमयतु यमुने वा परातापनीवः मार्गोपान्ते सुमेरोर्नुवतिकृतनतौ नाकधाम्नां निकाये वीक्ष्यव्रीडानतानां प्रतिकुहरमुखं किन्नरीणां मुखानि सूते सूयत्यपि सज्जडगतिवहतां कन्धरार्धैर्वलद्भिर्वाहानां व्यस्यताद्वः सममसमहरेर्हेषितं कल्मषाणि धुन्वन्तो नीरदालिर्निजरुचिहरिताः पार्श्वयोः पक्षतुल्याः तालुत्तानैः खलीनैः खचितमुखरुचश्च्योततालोहितेन उड्डीयेव व्रजन्तो व्यतिगतिवशादर्कवाः क्रियासुः क्षेमं हेमाद्रिहृद्यद्रुमशिखरशिरः श्रेणिशाखाशुकावः प्रातः शैलाग्ररङ्गे रजनिजवनिकापाय संलक्ष्य लक्ष्मीर्विक्षिप्ता पूर्वपुष्पाञ्जलिमुडुनिकरं सूत्रधारायमाणः यामेष्वङ्केष्व्याग्नः कृतरुचिश्चतुर्षेव जातप्रतिष्ठा मव्यात् प्रस्तावयन्नो जगदटनमहानाटिकां सूर्यसूतः आक्रान्त्याबाह्यमानं पश्मिव हरिणाबाहको ग्र्यो हरीणां भ्राम्यन्तं पक्षपाताज्जगति समरुचिः सर्वकर्मैकसाक्षी शत्रुं नेत्रश्रुतीनामवजेति वयो ज्येष्ठभावे समेऽपि स्थाम्नां धाम्नां निधिर्यः स भवदघ्नुदे नूतनस्तादनूरुः
दत्तार्घैर्दूरनम्रैर्वियति विनयतो वीक्षितः सिद्धसारथैः सानाथ्यं सारथिर्वः सदशशतरुचेः सातिरेकं करोतु आपीय प्रातरेव प्रततहिमपयः स्यन्दिनीरुन्दुभासो यः काष्ठादीपनोग्रे जडित इव भृशं सेवते पृष्ठतोर्कम् मुञ्चन् रश्मिन्दिनादौ दिनगमसमये शङ्घरंश्च स्वतन्त्र स्तोत्रप्रख्यातवीर्यो विरतहरिपदाक्रान्तिबद्धाभियोगः कालोत्कर्षाल्लघुत्वं प्रसभमधिपतौ योजयन्यो द्विजानां सेवाप्रीतेन पुष्णात्मसम इव कृतस्त्रायतां सोरुणो वः शातः श्यामालताया परशुर्युतमोरण्यवघ्नेरिवार्चिः प्राच्येवाग्रे गृहीतुं ग्रहकुमुदवनं प्रागुदस्तोग्रहस्तः ऐक्यं भिन्नन्द्युभूम्यो रवधिर्यो विधातेव विश्वप्रबोधे वाहानां वो विनेता व्यपनयतु विपन्नामधामाधिपस्य पौरस्त्यस्तोयदर्तोः पवन इव पतत्पावकस्येव धूमो विश्वस्येवादिसर्गः प्रणव इव परं पावनो वेदराशेः सन्ध्यानृत्योत्सवेच्छोर्यो मदनरिपोर्नन्दिनान्दीनिनादः सौरस्याग्रे सुखम्बो वितरतु विनतानन्दनः स्यन्दनस्य पर्याप्तं तप्तचामी करकटकतटे श्लिष्टशीतेतरांसा वासीदत्स्यन्दनाश्वानुकृतिमर्कते पद्मरागायमाणः यः सोत्कर्षां विभूषां कुरुति कुलक्ष्माभिदृशस्य मेरो रेनां शघ्नाय दूरं गमयतु स गुरुः काद्रवेयद्दिशो वः नीत्वाश्वान् सप्तकक्षा इव नियम्बशं वेत्रकल्पप्रतोद स्तूर्णं ध्वान्तस्य रासा वितर्जन इवोत्सारिते दूरभाजी पूर्वं पृष्ठो रथस्य चितिभृदधिपतिं दर्शयं स्त्रायताम्ब त्रैलोक्यास्थानदानोद्यतदिवस्पतेः प्राक्प्रतीहारपालः वज्रिञ्जातं विकासिक्षणकमलवनं भासि नाभासि वह्ने तातं नत्वाश्वपार्श्वान्नय्यं महिषं राक्षसा वीक्षितास्थ सप्तिंसिञ्च प्रचेतः पवनभजजवं वित्तपावेदितस्त्वं वन्दे शर्वेति जल्पन् प्रतिदिशमधिपान् पातु पुष्णोग्रनिर्वः पाषाणाशान्तपालादरुणवर्णतोमाग्रहीः प्रग्रहार्थं तृष्णां कृष्णस्य चक्रे जहिः नहि रथो याति मेनैकचक्रः योक्तुं युग्यं किमुच्चैः स्रवसमभिलषस्यष्टमं वृत्तशत्रोः त्यक्तान्यापेक्ष विश्वोपकृतिरिव रविः शास्तियं सोवताद्वः नो मूर्च्छाच्छिन्नवाञ्छः श्रमविवशवपुर्नैव नाप्यास्य शोषी पान्थः पथ्येतराणि क्षपयतु भवतां भासतोऽग्रे सरः यः संसृत्य त्रिलोकीमटति पटुतरैस्ताप्यमानो मयूखैरारादारामलेखामिव हरितमणिश्यामलामश्वपङ्क्तिम् सीदन्तोऽन्तर्निमज्जज्जडखुरमुशलाः सैकतेनाकनद्याः स्कन्दन्तः कन्दरालीः कनकशिखरिणो मेखलासु स्खलन्तः दूर्वं दूर्वास्थलोत्का मरकतदृशदिस्थास्नौ यन्नयाताः पूष्णो श्वाः पूरयंस्तैस्तदवतु जवनैर्हुङ्कृतेनाग्रगोवः पीनोरः प्रेरिताभ्रैश्चरमखुरुपुटाग्रस्थितैः प्रातरद्रा वादीर्घाङ्गैरुदस्तो हरिभिरपकताशङ्गनिः शब्दचक्रः उत्तानानूरुमूर्धा वनतिहठ भवद्विप्रतीपप्रणामः प्राह्वे श्रेयो विधत्तां सवितुरवतरन् व्योमवीथिं रथो वः ध्वान्तौघध्वंसदीक्षा विधिपटुवहता प्राक्सहस्रं कराणाम् अर्यम्णायो गरिम्णः पदमतुलमुपानीयताध्यासनेन सहस्रान्तानां नितान्तं भरम्यो मरुतामक्षमाणां विशोढुं स्कन्धात् स्कन्धं व्रजन्नो वृजिनविजितये भास्वतः स्यन्दनोऽस्तु योक्त्रीभूतान् युगस्य ग्रसितमेव पुरोदन्दशूकान् दधानो द्वेधा व्यस्ताम्बुवाः बलिविहितबृहत्पच्छविच्छेपशोभः सावित्रः स्यन्दनोऽसौ निरतिशयरयप्रीणितानूरुरेणः क्षेपीयो वो गरुत्मा निवहर्तु हरिच्छाविधेयप्रचारः एकाहेनैव दीर्घां त्रिभुवनपदवीं लङ्घयन् यो लघिष्ठः
पृष्ठे मेरोर्गरीयान् दलितमणिदृशत्विंशि पिंशंशिरांसि सर्वस्योपरिष्टादथ च पुनरधस्तादिवास्ताद्रिमूर्ध्नि ब्रन्धस्याव्यात्स एवं दुरधिगं परिस्पन्दनः स्यन्दनो वः धुर्ध्वस्ताग्रग्रहाणि ध्वजपटपवनान्दोलितेन्दूनि दूरं राहौ ग्रासाभिलाषादनुसरति पुनर्दत्तचक्रव्यथानि श्रान्ताश्वश्वासहेलाधुतविबुधधुनी निर्झरां भासि भद्रं देयासुरुवो दवीयो दिवि दिवस्पतेः स्यन्दनप्रस्थितानि अक्षेरक्षां निबध्य प्रतिसरवलयैर्योजयन्त्यो युगाग्रं धूस्तंभे दग्धधूपाः प्रहितसुमनसो गोचरे कूबरस्य चर्चाश्चक्रे चरन्त्यो मलयजपयसा सिद्धवध्वस्त्रिशन्यं वन्दन्ते यं द्युमार्गे सनुदतु दुरितान्यंसुमत्स्यन्दनो वः उत्कीर्णस्वर्णरेणुद्रुतखुरदलिता पार्श्वो शश्वदश्वैः अश्रान्तभ्रान्तचक्रक्रमनिखिलमिलन्नेमि निम्नाभरेण मेरोर्मूर्धन्यघम्बो विघटयतु रवेरेखवीथीरथस्य सोऽस्मो दत्ताम्बुरिक्तप्रकटितपुलिनोद्धूसरास्वरधुनिर्व नन्तुं नाकालयानामनिशमनुयतां पद्धतिः पङ्क्तिरेव छोदो नक्षत्रराशेरदयरयमिलच्चक्रपिष्टस्य धूलिः हेषह्लादो हरीणां सुरशिखरिदरीः पूरयन्नेमिनादो यस्याव्यातिब्रभानो सदिविभुः यथा व्यक्तचिह्नो रथो वः निस्पन्दानां विमानावलिविततदिवां देववृन्दारकाणां वृन्दैरानन्दसान्द्रोद्यममपि वहतां विन्दतां वन्दितुं नो मन्दाकिन्याममन्दः पुलिनभृतिमृदुर्मन्दरे मन्दिराभे मन्दारैर्मण्डितारं दधदरिदिन्कृच्छन्दनस्तान्मुदेवः चक्री चक्रारपङ्क्तिं हरिरप्च हरिन्धुर्जटिर्धुर्ध्वजान्ता नक्षं नक्षत्रनाथोरुणमपि वरुणः कुबराग्रं कुबेरः रङ्गः सङ्घः सुराणां जगदुपकृतये नित्ययुक्तस्य यस्य स्तौति प्रीतिप्रसन्नोऽन्वहमिमुरुचे सोऽवतात्स्यन्दनो वः नेत्राहीनेन मूले विहितपरिकरः सिद्धसाध्यैर्मरुद्भिः पादोपान्ते स्तुतोलं बलिहरिरभशाकर्षणाबद्धवेगः भ्राम्यन् व्योमाम्बुराशावशिशिरकिरणस्यन्दनः सन्ततम्बो दिश्याल्लक्ष्मीमपारामतुलितमहिमेवापरो मन्दराद्रिः यज्जायो बीजमहनामपहततिमिरं चक्षुषा मञ्जनं यत् द्वारं यन्मुक्तिभाजां यदखिलभुवना ज्योतिषामेकमोकः यद्वृष्ट्यम्भोनिधानं धरणिरससुधात्पानपात्रं महद्यद् दीशादीशस्य भासां तदधिकलमलं मङ्गलं मण्डलं वः वेलावर्धिष्णुसिन्धोः पैवखमिवार्धोद्गताग्रग्रहोणु स्तोकोद्भिन्नस्वचिह्न प्रसवम्योमधोरास्यमश्यन्मनांसि प्रातः पुष्णो शुभानि प्रशमयतु शिरः शेखरीभूतमद्रेः पौरस्त्यस्योद्गभस्तिस्तिमिततमतमः खण्डनं मण्डलं वः प्रत्युप्तस्तप्तहेमोज्ज्वलरुचिरचलः पद्मरागेण येन ज्यायः किञ्जल्कपुञ्जो यदलिकुलशितेरम्बरेन्दीवरस्य कालव्यालस्य चिह्नं महिततममहोमूर्ध्निरत्नं महद्यद् दीप्तांशोः प्रातरव्यात् तदविकलजगन्मण्डलं मण्डलं वः कस्त्रातातारकाणां पततितनुरवश्याय विन्दुर्यथेन्दुर्विद्राणादृक्स्मरारे रुरसिमुररिपोः कौस्तुभोनोद्गभस्तिः वहने सापहनवेव द्युतिरुदयगते यत्र तन्मण्डलं वो मार्तण्डीयं पुनीताद्युः च तमांसियो मृष्णन्महांसि यत्प्राच्यां प्राच्यकास्ति प्रभवति चेतः प्राच्यसा उज्जिहाना दिद्धं मध्ये यदहनो भवति तत्रुचा येन चोत्पाद्यते हः यत्पर्यायेण लोका नवति च जगतां जीवितं यच्च तद्दो विश्वानुग्राहि विश्वं सृजदपि चरवेर्मण्डलं मुक्तयेस्तु शुष्यन्त्यूढानुकारा मकरवस्तयो मारवीणां स्थलीनां एनोत्तप्ताः स्फुटन्तस्तडितितिलतुलां यान्तिगेन्द्रायुगान्ते
तच्चण्डांशोरकाण्डत्रिभुवनदहनाशङ्कया धाम कृच्छात् संहृत्यालोकमात्रं प्रलघुविदधतस्तान्मुदे मण्डलं वः उद्यद्युद्यानवाप्यां बहुलतमतमः पङ्कपूरं विदार्य प्रोद्भिन्नं पत्रपार्श्वेष्वविरलमरुणच्छायया विस्फुरन्त्या कल्याणानि क्रियाद्वः कमलव्योमहन्मण्डलं चण्डभानो रन्वीतं तृप्तिहेतो रसकृदलिकुलाकारिणा राहुणायत चक्षुर्दच्छद्दिशो यन्न तु दहति पुरः पूरयत्येव कामं नास्तं जुष्टं मरुद्भिर्यदिह नियमिनां ज्ञानपात्रं भवाब्धौ यद्वीतश्रान्तिशश्वद्भ्रमदविजगतां भ्रान्तिमभ्रान्तिहन्ति ब्रन्धस्याख्यादिरुद्धक्रियमथ चैताधायि तन्मण्डलं वः सिद्धैः सिद्धान्तमिश्रं श्रितविधिविबुधैश्चारणैश्चाटुगर्भं गित्या गन्धर्व मुख्यैर्मुहुरहिपतिभिर्यातु धानैर्यतात्म सार्धं साध्यैर्मुनीन्द्रैर्मुदितमतमनो मोक्षिभिः पक्षपातात् प्रातः प्रारभ्यमाणस्तुतिरवतुरविर्विश्ववन्द्योदयो वः भासामासन्नभावादधिकतरपटोश्चक्रवालस्य तापात् छेदादच्छिन्न गच्छत्तुरगकुर्पुटन्यासनिःशङ्कटङ्कैः निःशङ्गस्यन्दनाङ्गभ्रमणनिकषणात् पातु वस्त्रीप्रकारं तप्तांशुस्तत्परीक्षापर्युपरितः पर्यटनहाटकाद्रिं नो शुष्कं नाकनद्या विकसितकनकाम्भोजयाभ्राजितं तु प्लुष्टानयोपभोग्या भवति भ्रष्टरं नन्दनोद्यानलक्ष्मीः नो शृङ्गाणि द्रुतानि द्रुतममरगिरेः कालधौतानि धौता निद्धं धामद्युमार्गे मृदेति दयया यत्र शोर्कोऽवताद्वः ध्वान्तस्यैवान्तहेतुर्न भवति मलिनैकात्मनः पाप्मनोऽपि प्राक्पादोपान्तभाजां जनयति न परं पङ्कजानां प्रबोधं कर्ता निःश्रेयसानामपि न तु खलु यः केवलं वासराणां सोऽव्यादेकोद्यमेच्छा विहिद्बहुबृहद्विश्वकार्योर्यमावः लोटन्लोष्टाविचिष्टः श्रितशयनतलो निःसहीभूतदेहः सन्देही प्राणितव्ये सपदि दश दिशः प्रेक्ष्यमाणोऽन्धकाराः निःश्वासायासनिष्ठः परमपर्वशो जायते जीवलोकः शोके नेवान्यलोकानुदयकृतिगते यत्र शोर्कोऽवताद्वः क्रामं लोलोऽपि लोकांस्तदुपकृतिकृतावाश्रितस्थैर्यकोटिं नृणां दृष्टिं विजिह्मां विदधदपि करोत्यन्तरत्यन्तभद्रां यस्तापस्यापि हेतुर्भवति नियमिनामेकनिर्वाणदायी भूयात् स प्रागवस्थाधिकतरपरिणामोदयोर्कः श्रियेवः व्यापन्नर्तुर्न कालो व्यभिचरति फलं नौषधिर्वृष्टिरिष्टा नैष्टैस्तृप्यन्ति देवा न हि वहति मरुन्निर्मलाभानि भानि आशाः शान्तान भिन्यन्त्यवधिमुदधयो बिभ्रतिक्ष्माभृतक्ष्मां यस्मिंस्त्रैलोक्यमेवं न चलति तपतिस्तात्सूर्यः श्रियेवः कैलासे कृत्तिवासा विहरति विरहत्रासदेहोढकान्तः श्रान्तः शेते महाहावधिजलधि विना छद्मना पद्मनाभः योगोद्योगैकतानो गमयति सकलं वासरं स्वं स्वयंभूर्भूरित्रैलोक्या चिन्ताभृतिभुवनविभौ यत्र भास्वांसौव्यात् एतद्यन्मण्डलं खे तपति दिनकृतस्तारिचोर्चिंष्यानि द्योतन्ते तानि सामान्यमपि पुरुषो मण्डलेणुर्यजुंषि एवं यं वेद वेदत्रितयमयमयं वेद वेदी समग्रो वर्गः स्वर्गापवर्गप्रकृतिरविकृतिः सोऽस्तु सूर्यः श्रियेवः नाकौकः प्रत्यनीकक्षतिपटुमहसां वासवाग्रेसराणां सर्वेषां साधुपातां जगदितमदितेरात्मजत्वे समेऽपि एनादित्याभिधानं निरतिशयगुणैरात्मनि न्यस्तमस्तु स्तुत्यस्त्रैलोक्यवन्द्यैस्त्रिदशमुनिगणैः शोंसुमान् श्रेयसेवः भूमिं धाम्नोऽभिवृष्ट्या जगति जलमयीं पावनीं संस्मृताव प्याग्नेयीं दाहशक्त्या मुहुरपि यजमानां यथा प्रार्थितार्थैः लीनामाकाश एवामृतकर्घटितां ध्वान्तपक्षस्य पर्वणि अणेवं सूर्योष्टभेदां भव्यो भवतः पातु बिभ्रत्स्वमूर्तिम्
प्राक्कालो निद्रपद्माकरपरिमलनाविर्भोत्पादशोभो भक्त्या त्यक्तो रूखेदोद्गतिदिवि विनताशूनुनानीयमानः सप्ताश्वाप्ता परान्तान्यधिकमधर्यन्यो जगन्ति स्तुतोलं देवैर्देवः सपायादपर इव मुरारातिरहनां पतिर्वः यः स्रष्टापां पुरस्तादचलवरसमुभ्युन्नतेर्हेतुरेको लोकानां यस्त्रयाणां स्थित उपरि परं दुर्विलङ्घेन धाम्ना सद्यः सिद्ध्यै प्रसन्नद्युतिशुभचतुराशामुखस्ताद्विभक्तो द्वेधा वेधा इवाविष्कृतकमलरुचिः सोर्चिषामाकरो वः सादृद्युर्वीनदीशा दिशति दश दिशो दर्शयन् प्राग्दृशो यः सादृश्यं दृश्यते नो सदश शतदृशित्रैदशे यस्य देशे दीप्तांशुर्वः सदृश्याद् स्यो युगदशादर्शितद्वादशात्मा शंसास्त्यश्वांस्य यस्या सयविदतिशयाद्दन्दशूकासनाद्यः तीर्थानि व्यर्थकानि हृदनदसरसि निर्झराम्भोजिनीनां नोदन्वन्तो नुदन्ति प्रतिभयमशुभशुभ्रपातानुबन्धी आपो नाकापगाया अपि कलुषमुषो मज्जतां नैव यत्र त्रातुं यातेऽन्यलोकान् सदिशतु दिवसस्यैकहेतुर्हितं वः एतत्पातालपङ्कप्लुतमिव तमसैवैकमुद्गाढमासी दप्रज्ञाता प्रतर्क्यं निरवगति तथा लक्षणं सुप्तमन्तः यादृक्सृष्टेः पुरस्तान्निशि निशि सकलं जायते तादृगेव त्रैलोक्यं यद्वियोगादवतुरविरसौ सर्गतुल्योदयो वः द्वीपे योस्ताचलोऽस्मिन्न भवति खलु स एवापरत्रोदयाद्रिर्यायामिन्युज्ज्वलेन्दुद्युतिरिह दिवसोऽन्यत्र तीव्रा तपःसा यद्वश्यौ देशकाला विति नियमयतो नोतु यं देशकाला भव्यात्स स्वप्रभुत्वाहितभुवनहितो हेतुरहनामिनो वः व्यग्रैरग्रग्रहेन्दुग्रसन्गुरुभरैर्नो समग्रैरुदग्रैः प्रत्यग्रैरीशदुग्रैरुदयगिरिगतो गोगणैर्गौर्यङ्गाम् उद्गाढार्चिविलीनामरनगरनगग्रावगर्भामिवाहना मग्रे श्रेयो विधत्ते ग्लपयतु गहनं स ग्रहग्रामणिर्वः योनिः साम्नां विधाता मधुरिपुरजितो धुर्जटिः शङ्करोऽसौ मृत्युः कालोलकायाः पतिरपि धनदः पावको जातवेदाः इत्थं संज्ञाडवित्था दिवदमृतभुजां या यदृक्षा प्रवृत्ताः तासामेको विधेयस्तदनुगुणगुणैर्यः स सूर्योऽवताद्वः देवः किं मान्धवः स्यात् प्रियसुहृदथवाचार्य आहुष्वितर्यो रक्षा चक्षुर्नुदीपो गुरुरुतजनको जीवितं बीजमोजः एवं निर्णीयते यः क इव न जगतां सर्वथा सर्वदासौ सर्वाकारोपकारी दिशतु दशशताभीषुरभ्यर्थितं वः श्लोकालोकस्य भूत्यै शतमिति रचिताः श्रीमयूरेण भक्त्या युक्तश्चैतान् पठेद्यः सकृदपि पुरुषः सर्वपापैर्विमुक्तः आरोग्यं सत्कवित्वं मतिमतुलबलं कान्तिमायुः प्रकर्षं विद्यामैश्वर्यमर्थं सुखमपि लभते सोऽत्र सूर्यप्रसादात् इत्यलम् इति श्री मयूर कविप्रणीतं सूर्यशतकं समाप्तम्।